ॐ श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिरहर्तिवन्तो ष्टूयमानोऽप्यगुणो विभुर्विजयतेतराम् पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र उत्तरार्धं पठन्तः स्मः। उत्तरार्धे अपि कृदन्तप्रपञ्चं पठन्तः स्मः। कृदन्तप्रकरणे अपि पूर्वकृदन्तप्रकरणम् अस्माभिः गते पाठे पठितं। तत्र गतपाठे एकमेव सूत्रम् अस्माभिः पूर्वकृदन्तप्रकरणस्य अन्तिमं सूत्रं च पठितं, कर्तरि चर्षिदेवतयोः इति। अत्र पुवः संज्ञायाम् इत्यत्र यदुक्तं तद् ऋषौ करणे पुवः इत्रः इति प्रत्ययः स्यात् ऋषौ करणे, नाम ऋष्यर्थे करणे, देवतार्थे तु कर्तरि इति। च ग्रहणसामर्थ्यात् गतसूत्रात् तत्र गतसूत्रे उक्तः विषयः अत्र स्वीकृतः। ततः पुत्र नाम तत्र आदौ स्पष्टता कृता ऋषिः वेदमन्त्रः तदुक्तं ऋषिणा इति दर्शनात्। ततः पूयते अनेन इति पवित्रं, देवतायां तु अग्निः पवित्रं समापुनातु इति तत्र उदाहरणद्वयं करणे कर्तरि च क्रमशः दृष्टम्। गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः इत्थमासन्। कर्तरि च पवित्रमिति पावमान्यादिसूक्तम्, अग्निः पवित्रमिति पुनातीत्यर्थः, सामान्याभिप्रायमेकवचनं, नपुंसकत्वं च इति तत्र एतावान् विशेषः गते पाठे प्रवृत्तः। लघुः पाठः गतपाठः प्रवृत्तः च। पूर्वकृदन्तप्रकरणमपि सम्पन्नतां गतम्। मित्राणि, अधुना अस्माभिः अग्रिमं प्रकरणं पठनीयं वर्तते। तत्र अग्रिमप्रकरणं भवति उणादिप्रकरणं। मूलं पश्यामश्चेत् अथोणादयः। अस्य उणादिप्रकरणस्य तत्र प्रथमः पाठः अस्माकं क्रमे आरम्भः भवति। तत्रापि प्रथमः पादः अस्माभिः आरभ्यते। समग्रे अपि उणादिप्रकरणे 5 पादाः भवन्ति। तत्र प्रथमः पादः अस्माभिः अधुना पठिष्यते। तत्र व्याख्यातासूत्रस्य आरम्भं करिष्यति, परन्तु ततः पूर्वम् उणादिसूत्राणां किञ्चन ऐतिह्यम् अपि च अपेक्षितान् अन्याश्च विशिष्टान् विचारान् अस्माकं पुरतः स्थापयन्नस्ति। वयं जानीमः पाणिनेः अष्टाध्याय्याम् उणादयो बहुलम् इति एकं सूत्रं पठितम्। तत्र तेषां बहुलं प्रवृत्तिः उच्यते। कौमुद्यां तु तस्य अर्थः एते, नाम उणादयः वर्तमाने संज्ञायां च बहुलं स्युः। तत्र केचित्
अविहिताः अपि ऊह्याः इत्यादिकं सर्वम् अस्माभिः एतत् प्रकरणसमाप्तेः अनन्तरं पठिष्यते। उणादयो बहुलमिति सूत्रम् उत्तरकृदन्तप्रकरणस्य प्रथमं सूत्रम्। तत्र व्याख्याता कथयति, अथ कृवापाजीत्यादीनि उणादिसूत्राणि मूले प्रौढमनोरमायाञ्च स्फुटं व्याख्यातानि। इमानि सूत्राणि सिद्धान्तकौमुद्याः मूले स्वयं ग्रन्थकर्त्रा, अपि च सिद्धान्तकौमुद्याः व्याख्यायां प्रौढमनोरमायां स्वयं ग्रन्थकर्त्रा स्फुटं व्याख्यातानि सन्ति। अस्माभिरपि अनतिविस्तरेण व्याख्यायन्ते इति। नाम वयं बहु विस्तरेण तु अत्र न वदिष्यामः, तथापि व्याख्यां कुर्मः, अवश्यं कुर्मः। तानि च इमानि सूत्राणि शाकटायनमुनिप्रणीतानि न तु पाणिनिना प्रणीतानि। सम्यक्। पाणिनिः एतानि सूत्राणि न रचितवान्, शाकटायन ऋषिः पाणिनेरपि प्राक्तनः सः रचितवान्। कथयति, उणादयो बहुलमिति सूत्रे भाष्ये नाम च धातुजमाः निरुक्ते व्याकरणे शकटस्य च तोकम् इति वार्तिकव्याख्यावसरे अभिहितम्। सम्यक्। तत्र उक्तम्, उणादीनां शास्त्रान्तरपठितानां साधुत्व अभ्युज्ञानार्थं बहुलग्रहणम् इति कैयटः। न उणादयो बहुलम् इत्यत्र बहुलग्रहणम् इति। सम्यक्। उणादीनां शास्त्रान्तरपठितानां साधुत्व अभ्युज्ञानार्थम् अत्र अपि च, परन्तु इदमेव न, अन्यानि अपि बहूनि प्रयोजनानि बहुलग्रहणस्य सन्ति। उणादयो बहुलम् इत्यत्र तानि युगपदेव अग्रे अनुपदमेव अग्रे पठिष्यन्ते। अपि च भाष्ये यदुक्तं किं पूर्वं पङ्क्तिः नाम च धातुजमाः निरुक्ते व्याकरणे शकटस्य च तोकम् इति। तत्र भाष्यस्य इदं स्थानं दृष्ट्वा, नाम एतावत्या एव पङ्क्त्या उणादिसूत्राणि शाकटायनप्रणीतानि इति स्पष्टं न भवति। अतः तत्रत्यं भाष्यं सकृत् द्रष्टव्यं। तत्र शकटस्य विचारः अत्र कृतः वर्तते। अतः कथं शाकटायनः अत्र ग्राह्यः अथवा तत्र कः प्रसङ्गः इति द्रष्टव्यम्। अस्तु, अग्रे न हि येषां पाणिनीयत्वे शास्त्रान्तरशब्दः युज्यते। एवं खलु। तत्र कैयटः कथयति खलु, उणादीनां शास्त्रान्तरपठितानां साधुत्व अभ्युज्ञानार्थं बहुलग्रहणमिति कैयटः। एवं खलु। तर्हि तत्र नाम पाणिनीयत्वं यदि स्यात् तर्हि शास्त्रान्तरशब्दः अत्र न प्रयुज्येत। सम्यक्। वस्तुतः तद् भाष्यस्य पङ्क्तिः उपरि प्रदत्ता खलु, तस्याः पङ्क्तेः व्याख्यावसरे अथवा उणादयो बहुलमित्यत्र बहुलग्रहणविषये कैयटस्य एवम् अभिमतं वर्तते। तर्हि तत्र कथयन् अस्ति व्याख्याता, येषां पाणिनीयत्वे शास्त्रान्तरशब्दः न युज्यते वा न वा, कैयटस्य मतानुसारं, कैयटस्य एतां पङ्क्तिं दृष्ट्वा। अन्यथा यदि पाणिनेः एव इमानि सूत्राणि स्युः तर्हि तु शास्त्रान्तरशब्दप्रयोगः एव न क्रियेत। कथयति अग्रे, उणादिप्रत्ययान्ताः शब्दाः पाणिनिमते अव्युत्पन्नाः एव। पाणिनिस्तु अव्युत्पन्नान् स्वीकरोति एतान् शब्दान्। कथयति, अपि च एतान् विचारान् यान् वयं पठन्तः स्मः, व्याख्यात्र आरम्भे ये एते विचाराः आरब्धाः वर्तन्ते, त इमे विचाराः अस्माभिः शेखरग्रन्थे द्रष्टुं शक्यन्ते। अयं
अपि उद्धरणं दास्यति यत् इदं शेखरे स्पष्टम् इति कथयति। अत एव आयनेयिनीयः नाम पाणिनिमते अव्युत्पन्नाः इति कथमुच्यते कथयति। अत एव आयनेयी इति सूत्रे प्रातिपदिकविज्ञानाच्च भगवतः पाणिनेः सिद्धम् उणादयो हि अव्युत्पन्नानि प्रातिपदिकानि इति भाष्ये उक्तम्। इदं स्पष्टम् अस्ति। सम्यक् भाष्यकारेण एव तथा उक्तं वर्तते यत् पाणिनेः मते उणादीनि अव्युत्पन्नानि प्रातिपदिकानि सन्ति इति कथयति। अत एव च आदेशप्रत्यययोः इति सूत्रभाष्ये उणादयो हि अव्युत्पन्नानि प्रातिपदिकानि इत्युक्त्वा तर्हि सर्पिषा यजुषा इत्यादौ अप्रत्ययत्वात् षत्वाभावमाशङ्क्य बहुलग्रहणात् प्रत्ययसंज्ञाम् अवलम्ब्य षत्वं साधितं। प्रायः इदुपधस्य चावृत्तयः इत्येतस्मिन् विषये इदमुच्यमानमस्ति। किं बहुलग्रहणम् उणादयो बहुलम् इत्यत्र बहुलग्रहणात् प्रत्ययसंज्ञाम् अवलम्ब्य षत्वं साधितम् सम्यक् इति उक्तं। व्युत्पत्तिपक्षश्च निराकृतः व्युत्पत्तिपक्षस्य तु निराकरणं कृतं वर्तते। आदेशप्रत्ययोः इत्यनेन एव क्व सर्पिषा यजुषा इत्यत्र सर्पिस् इकारात् परतः सकारः अस्ति सः कदा सम्भवेत् यदि प्रत्ययावयवः स्यात् तदैव खलु। यजुष् इत्यत्र उकारात् परतः सकारः अस्ति तस्य षत्वं कदा सम्भवेत् यदा प्रत्ययावयवः स्यात् केन आदेशप्रत्ययोः इत्यनेन। सम्यक् व्युत्पत्तिपक्षश्च निराकृतः बहुलग्रहणसामर्थ्यादेव तथा एवं प्रत्ययकल्पना तत्र कृता वर्तते उणादयो बहुलमित्र बहुलं पुरस्कृत्य कथयति। अतः अपि उणादिसूत्राणां न पाणिनीयत्वं नाम इदमपि भाष्ये उक्तं विवरणम् अत्र प्रमाणं भवति पाणिनीयसूत्राणि तत्र उणादिसूत्राणि पाणिनीयानि न वर्तन्ते इति अग्रे कथयति। अतएव अजेर्व्यघञपोः इति सूत्रभाष्ये अजधातोः युप्रत्यये प्रकृतेर्वीभावे वायुशब्दः व्युत्पादितः। सम्यक् कथयति। उणादिसूत्राणां नाम तत्र अजधातोः युप्रत्यये एवम् अस्तु। उणादिसूत्राणां पाणिनीयत्वे हि कृवापायीति उणादिसूत्रेण उप्रत्ययमाश्रित्यैव व्युत्पाद्येत एवं खलु। अजधातोः युप्रत्यये प्रकृतिर्वीभावे वायुशब्दः एवं रीत्या प्रकारान्तरेण व्युत्पादनस्य नाम बहुलग्रहणमाश्रित्य व्युत्पादनस्य अपेक्षा का। तर्हि कृवापाजी इत्यादि उणादेः प्रथममेव सूत्रकारस्य नाम पाणिनेः उणादिग्रन्थस्य प्रथममेव सूत्रम् आदाय इदं व्युत्पाद्येत परन्तु तथा तु भाष्ये न कृतं खलु कथयति। एवञ्च क्वचित् भाष्ये उणादीनां व्युत्पन्नत्वाश्रयणं शास्त्रान्तरमूलकमेवेति शब्देन्दुशेखरे प्रपञ्चितम्। उणादीनि व्युत्पन्नानि प्रातिपदिकानि इत्यपि पक्षः वर्तते इति एतेन ज्ञायमानमस्ति एतया पङ्क्त्या अग्रे कथयति। तथा च क्विवचीत्यादिसूत्राणां तथाविधवार्तिकानां च न पौनरुक्त्यशङ्का पौनरुक्त्यस्य शङ्का न कर्तव्या। नाम क्विवचित् तु वार्तिकम् अस्ति अपि च उणादिसूत्रमपि वर्तते। तर्हि पाणिनीये सकृद्दृश्यते तर्हि उणादिसूत्रत्वेनापि पुनः तत् पाणिनीयत्वेनैव अङ्गीकारे द्विरुक्तिदोषः स्यात् खलु परन्तु तथा नास्ति। इमानि सूत्राणि पाणिनीयानि न सन्ति एव। पाणिनीयं नाम त्रिमुनिना यद्भणितं तत्सर्वं पाणिनीयमेव। त्रिमुन्यन्तरेण केनचन त्रिमुनिभिन्नेन केनचन ऋषिणा यदुक्तं तत्तु पाणिनीयन्न एवं खलु। अतएव वयम् आरम्भादेव शृण्वन्तः स्मः खलु किम् उणादयः व्युत्पन्नानि प्रातिपदिकानि इत्यपि पक्षः अस्ति लक्ष्यानुरोधेन। उणादयः अव्युत्पन्नानि प्रातिपदिकानि इत्यपि
पक्षः अस्ति, लक्ष्यानुरोधेन शास्त्रे पक्षद्वयमपि स्वीक्रियते। समीचीनम्। इति एतावत् उक्त्वा ईषदैतिह्यं किञ्चित् सिद्धान्तपक्षञ्च आश्रित्य अधुना अत्र प्रकरणारम्भं करोति। यद्यपि मूले इमानि पाणिनीयानि सूत्राणि अपाणिनीयानि वा इति चर्चा नास्ति, कौमुदीग्रन्थस्य व्याख्यायां कदाचित् एषा चर्चा कृता स्यात्, प्रौढमनोरमायां शेखरे तु अस्ति इति उच्यमानमेव अस्ति। आम्, ततः अथोणादयः व्याख्याता अधुना आरम्भं करोति सूत्रस्य। तत्र प्रथमं सूत्रं भवति, व्याख्याता इङ्गितं करोति कृवापाजि। तत्र मूले पश्यामश्चेत् कृवापाजि मे स्वदिसाध्यशूभ्य उणु इति सूत्रं वर्तते। प्रथमस्य पादस्य प्रथमं सूत्रमिदं वर्तते। वयं उणादिसूत्राणां पञ्चपादिपाठं पठन्तः स्मः। क्वचित् दशपादिपाठः अपि लभ्यते। दशपादिपाठः यः वर्तते तत्र एतावन्ति एव सूत्राणि वा इतोपि अधिकानि वा, अथवा इमानि एव सूत्राणि दशसु पादेषु विभक्तानि सन्ति वा इति द्रष्टव्यं। सद्यः तु वयं पञ्चपादान् एव पठन्तः स्मः। अस्तु। प्रकृते विग्रहः कथं? कृ च वाश्च पाश्च जिश्च मिश्च स्वादिश्च साधिश्च अशूश्च अष्टौ सन्ति एते। व्याख्याता सर्वेषामपि अर्थं कथयन्नस्ति। डुक्रियकरणे वागतिगन्धनयोः पापाने जि अभिभवे डुमियप्रक्षेपणे स्वद आस्वादने साधसंसिद्धौ अशुव्याप्तौ येषां द्वन्द्वात् पञ्चमी इतरेतरयोगद्वन्द्वः भवति। समीचीनं। ततः एभ्यः उणप्रत्ययः स्यात् कर्तृर्थे इत्यर्थः। यतः उणादयो बहुलम् इत्यत्र इति सूत्रं यत् सूत्रकारेण पठितं, तत्र तस्य ग्रहणम् अष्टाध्याय्यां कृत्सु कृतं वर्तते। एवं किल? कृत्सु अन्तर्भावकारणात् उणादयः अपि कृतः वर्तन्ते। कर्तरि कृत् इति उक्तम् अस्ति, अतः कर्तृर्थे एते भवन्ति। अतः परन्तु बहुलग्रहणसामर्थ्यात् बहुविधं परिवर्तनम् अथवा लक्ष्यानुरोधेन बहुविधम् अपेक्षितं वयं मध्ये मध्ये द्रक्ष्यामः। सद्यः तु कर्तृर्थे एते प्रत्ययाः भवन्ति। अत्रापि च उणुय् इति यः प्रत्ययः वर्तते सः कर्तृर्थे विहितः वर्तते इति चिन्तनीयम्। अपि च उण् आदिः येषान्ते उणादयः, सम्यक्। यतः प्रथम एव प्रत्ययः अत्र उण् इति पठितः वर्तते इति कृत्वा। ततः व्याख्याता उदाहरणं पश्यति। कारुरिति पठति। कारुरिति मूले करोति इति कारुः, सम्यक् इति अस्ति। व्याख्याता कथयति कर्तरि उणि अचोण्यणिति इत्यनेन वृद्धौ च रूपं। कृ उण् णित् अस्ति सः, अतः अचोण्यणिति इत्यनेन ऋवर्णस्य वृद्धिः भवति। उरण्रपरः इत्यनेन रः परत्वेन आयाति। क आर् उकारु विभक्तिकार्ये कृते कारुः इति रूपं सिद्धं भवति। सम्यक्। अग्रे गच्छति। विश्वकर्मणीनाकारुस्त्रिषु कारकशिल्पिनोः इति मेदिनी। करोति इति कारुः
शिल्पिकारकश्च शिल्पिकारकश्च तत्र नाम कारुः कश्चन शिल्पी भवति अथवा कारकः अपि भवति। तत्र मेदिनीकोशस्य तत्र प्रमाणं दत्तवान् व्याख्याता। अस्तु, इदानीं अपरः धातुः दृश्यते अत्र वा इति। तत्र कथयति वा धातोः उणप्रत्यये एवं खलु, तत्र एवं वा धातोः उणप्रत्यये युग् विधिं समारयति। आतो युग् इति मूले आतो युक्चण् कृतोः इति पूर्वं पठितं खलु अस्माभिः। अतः वातीति वायुः इति कथयति वागतिगन्धनयोः। अतः वा उ युक् वा य उ वायु विभक्तिकार्ये कृते वायुः वायु वायवः इत्यादीनि रूपाणि अत्र अवगन्तव्यानि। सम्यक्। ततः अग्रिमः धातुः पा इति भवति। अग्रे कथयति व्याख्याता पायुर्गुदस्थानमिति। मूले उक्तं खलु पायुर्गुदस्थानं कथयति। तत्र पापाने इति धातोः उणि आतो युगजन् कृतोः इति भावः। उदाहरणं तत्र कोशप्रमाणमपि ददाति। गुदन्त्वपानं पायुर्ना, पुल्लिङ्गे अस्ति पायुशब्दः इत्यमरः। पारक्षणे इत्यस्मात् उणि तु रक्षकः अभिधीयते, रक्षकोऽप्यभिधीयते। तत्र भिन्नः अर्थः भवति तर्हि पायुः इत्येतस्य। पापाने इति चेत् तर्हि तु पायुः इति गुदस्थानं, मलद्वारं यद्भवति प्राणिषु तत्। समीचीनम्। अपि च उणादिसूत्राणां पठनेन अस्माकम् इतोपि शब्दज्ञानं वृद्धं भविष्यति। यद्यपि सर्वत्र शब्दज्ञानमेव अस्ति अस्माकं पाणिनिशास्त्रे, उणादिनापि विशिष्टानां शब्दानां ज्ञानं भविष्यति। जि अभिभवे इति अग्रिमः धातुः सूत्रे पठितः अस्ति। कृवापा जि। तत्र मूले कथयति जयति अभिभवति रोगान् जायुः औषधम् इति। व्याख्याता कथयति उणि वृद्धौ आयादेशे रूपम्। उणि परतः वृद्धिर्जायते, ततः आयादेशः भवति। सम्यक्। कथयति अगदो जायुः इत्यमरकोशः। सम्यक्। तर्हि अयं नूतनः शब्दः पठितः अस्माभिः, जायुः अर्थात् औषधम्। अस्तु, अग्रे धातुः दृश्यते मि। डुमीय प्रक्षेपणे इति धातुः तत्र वर्तते। व्याख्याता कथयति डुमीय प्रक्षेपणे इत्यस्मात् उणि वृद्धिं बाधित्वा मीनादिमिनोति दीङान् ल्यपि च इति आत्वे का स्थितिः जाता? जा उ आतो युक्चण् कृतोः, क्षन्तव्यं मा उ आतो युक्चण् कृतोः इति यकि रूपं किम्? मायुः। एवं खलु। तत्र मूले पश्यन्तु, मिनोति प्रक्षिपति, प्रक्षेपकार्थः धातुः खलु। मिनोति प्रक्षिपति देहे उष्माणम् इति मायुः पित्तं। मायुः इति पित्तस्य नामान्तरं भवति। मायुः पित्तं कपः श्लेष्मा इत्यमरः इति अस्ति। अग्रे धातुः गृहीतः स्वदि इति। इका निर्दिष्टः खलु सूत्रे स्वद आस्वादने। तर्हि तत्र स्वद धातोः उण् अतोपधायाः इत्यनेन वृद्धिः। स्वाद उ स्वादु विभक्तिकार्ये कृते स्वादुः इति सिद्ध्यति। व्याख्याता कथयति स्वदते रोचते स्वादुः पटः। स्वदते रोचते इति स्वादुः पटः, स्वादिष्ठं यद्भवति, रुचिकरं यद्भवति। पटः इति तु कस्मिन्
अर्थे अत्र प्रयुक्तं, प्रायः वस्त्रार्थे एव प्रयुक्तं स्यात्। यतः स्वद आस्वादने वर्तते, परन्तु भक्षणार्थे आधिक्येन अस्य धातोः प्रयोगं वयं कुर्मः। नाम यस्य रुचिः जिह्वया गृह्यते तदर्थम् अस्य प्रयोगं कुर्मः। पटः इति यद् उच्यमानमस्ति इति कस्मिंश्चित् भक्षणार्थे पदार्थविशेषे शब्दः प्रयुक्तः चेत् वक्तुं न शक्यते, कोशे अर्थान्तराणि द्रष्टव्यानि। वस्त्रार्थे प्रयुक्तं चेत् तर्हि तु तत्र सामान्येन रुचिः, नाम आम् एतद् मया धरणीयम् इति तत्र रुचिमत्वम् अत्र द्रष्टुं शक्यते। अग्रे कथयति विशेष्यनिघ्नोऽयम्। एवं कथयन् अग्रे, स्वादुफलमित्यपि बोध्यं, तर्हि पटः इति वस्त्रार्थे एव प्रयुक्तम्। तर्हि स्वदास्वादने इति जिह्वया आस्वाद्याय पदार्थाय एव प्रयुज्यते इति नास्ति इति व्याख्यातुः विवरणेन तत्र स्पष्टः विषयः जायमानः अस्ति। कथयति साध्नोति परकार्यम् इत्यर्थे उण्। तत्र अग्रे धातुः साधसंसिद्धौ वर्तते खलु, अतः साधनोति परकार्यम् इति कर्तरि उण् इत्यर्थे कर्तरि उण् साधधातुः। तर्हि साध उ मूले उक्तं खलु साध्नोति परकार्यं। साधुः नाम कदाचिदपि तत्र स्वं यावदेव सीमितः न भवति, सः तु परेषां कार्याणि एव साधयति सर्वदा अपि, अतः सः साधुः भवति इति। अशुव्याप्तौ इति अन्तिमः धातुः दृश्यते सूत्रे। तत्र कथयति आशु शीघ्रं, मूले अश्नुते आशु शीघ्रं, अश्नुते तत्र व्याप्त्यर्थकः धातुः, अतः अशधातोः उण् प्रत्ययः उपधः वृद्धिः यतः णित् अस्ति केन, अतः उपधायाः इत्यनेन, अतः आशु उ आशु शीघ्रं। तत्र व्याख्याता कथयति विलम्बाभावमात्रपरत्वे क्लीबम् इति। विलम्बाभावमात्रार्थे अत्र क्लीबं नाम नपुंसकलिङ्गत्वं भवति इति भावः। कथयति तद्विशिष्टद्रव्यपरत्वे तु त्रिलिङ्गमिति बोध्यं, यथा आशुः अश्वः, एवं खलु। कथयति अग्रे कथयति प्रायः सूत्रगतः विशेषः सम्पन्नः। अग्रे किं कथयन् अस्ति पश्यामः। उणादयो बहुलम् इति बहुलवचनान् लक्ष्यानुसारेण व्यवस्था, व्यवस्था इति जातमस्ति, तत्र यकारः योजनीयः। प्रथमवकारम् अपाकृत्य तत्र यकारः द्रष्टव्यः। व्यवस्था नाम लक्ष्यानुसारेण व्यवस्था भवति। कथयति रः त्यागे इत्यस्मात् उणि उपधः वृद्धौ राहुः इति भवति। तर्हि रः धातुः तु अत्र न गृहीतः, तथापि बहुलग्रहणसामर्थ्यात् भवति। कुत्र क्व उणादयो बहुलम् इति तत् स्पष्टम् उक्तमेव, यद्यपि सूत्रं पश्चात् पठिष्यते। आदौ सर्वाणि उणादिसूत्राणि अस्माभिः पठनीयानि, परन्तु सर्वत्र उणादयो बहुलम् इति न विस्मर्तव्यमपि। अत एव मया आरम्भे तस्य सामान्यतया अर्थः उक्तः। बहुलं नाम किम् इति तु वयं जानीमः एव, क्वचित् प्रवृत्तिः क्वचिदप्रवृत्तिः, क्वचित् विभाषा क्वचिदन्यदेव, विधेर्विधानं बहुधा समीक्ष्य चतुर्विधं बाहुलकं वदन्ति इति। अग्रे कथयति एवं वसनिवास इत्यस्मात् उण् वसन्ति अस्मिन् इति वासुः, वासुश्चासौ देवश्च वासुदेवः। यद्यपि वसुदेवस्य अपत्यमित्यर्थे ऋष्यन्धकवृष्णिकुरुभ्यश्च इत्युणि वासुदेव इति रूपं सिद्धं, तथापि तद्व्युत्पत्त्यनन्तरमिति भावः। न तत्तु भिन्ना व्युत्पत्तिः, परन्तु एवमपि व्युत्पत्तिः सम्भवति इति। सम्यक्। मूले किं कथयति आशुर्व्रीहिः पाटलः स्यात् इति, नाम अत्र अर्थान्तरे वर्तते।
तत्र विलम्बाभावपक्षे क्लीबत्वम् इत्युक्तं खलु। अतः धान्यार्थे चेत् व्रीहिः तत्र व्रीहेः पुंलिङ्गे विद्यमानस्य व्रीहिशब्दस्य यदि प्रकृते विशेषणत्वेन आशुशब्दः स्वीक्रियते तदा अस्य पुल्लिङ्गत्वं भवति। यथा आशुः व्रीहिः पाटलः स्यात् इति। पाटलः नाम श्वेतरक्तवर्णः इति कोशादिषु दृश्यते। अस्तु, अग्रे पश्यामः कः विशेषः। आम्, अग्रिमं सूत्रम् अधुना पठ्यते। अग्रे उणादिसूत्रं, द्वितीयं सूत्रं। तत्र मूले व्याख्यायाञ्च सूत्रं दृश्यते, छन्दसीणः इति। छन्दसि इति सप्तमी विभक्तेः एकवचनं भवति। ततश्च इणः इति पञ्चम्यन्तं भवति। तत्र व्याख्याता कथयति उणित्यनुवर्तते, नाम प्रथमं सूत्रं यदस्माभिः पठितं, कृवापाजीमिस्वदि साध्यशुभ्य उण् इत्यस्मात्। सम्यक्। अर्थञ्च कथयन् सूत्रस्य, इणगतौ इत्यस्मात् धातोः छन्दसि उण् भवति इत्यर्थः। सम्यक्। एति गच्छति इत्याहुः इति। मान आयौ इति तत्र मन्त्रः यः उक्तः, नाम छन्दसि पठितस्य मन्त्रविशेषस्य उदाहरणत्वेन अत्र उपस्थितिः कृता वर्तते। एति गच्छति इति आयुः इति उच्यमानमस्ति। पुल्लिङ्गोऽयं गच्छति इत्यायुः इति। तर्हि प्रकृते इ इण एवं खलु। तत्र एवम् इण धातुः अत्र वर्तते। इण तस्य इ अवशिष्य ततः उण् प्रत्ययः, इ उण् णित्, अतः आदिवृद्धिः भवति। ऐ उ यचो यवायावः इत्यनेन आयादेशः भवति। आय उ आयु, आयुः आयु आयवः उदाहरणे तु सप्तमी श्रूयमाणा अस्ति। छन्दसः उदाहरणं यद्दत्तं, मान आयौ। सम्यक्। अपि च प्रकृते आम्, आयुष् इति शब्दः उस् प्रत्ययान्तः, सः तु भिन्नस्थले अस्माभिः पठिष्यते। समीचीनं, सः भिन्नः विषयः। परन्तु प्रकृते तु तत्र छान्दसम् इदम् उदाहरणमिति कृत्वा तस्य पुल्लिङ्गता एव अत्र स्वीक्रियते। अपि च प्रकरणान्तरे तु अस्माभिः प्रकरणान्तरेषु तु अस्माभिः इत्थं दृष्टं यत् तत्र नाम वयं तत्र एव प्रकरणे, नाम लौकिकप्रकरणं चेत् तत्र लौकिकानि एव सूत्राणि, नाम वैदिकसूत्राणि न भवन्ति। नाम ग्रन्थकारेण तत्र वैदिकप्रक्रियायामेव वैदिकसूत्राणि व्याख्यायन्ते। कानिचन पूर्वं किञ्चन प्रयोजनं पुरस्कृत्य व्याख्यातानि अपि, यथा ह्यः एव गतपाठे एव अस्माभिः तत्र दृष्टं वर्तते। परन्तु अत्र तु अस्माभिः वेदसम्बद्धं वा सूत्रं भवतु, कीदृशं वा सूत्रं भवतु, तत् अस्माभिः
अत्रैव पठनीयं वर्तते, तस्य पठनम् अत्रैव भविष्यति। अस्तु, पुल्लिङ्गोऽयम् इति उक्तवान्। एतत् सूत्रगतः च विषयः सम्पन्नः। अधुना अग्रिमं सूत्रं पठामः। तत्र व्याख्याता अग्रिमसूत्रं प्रति इङ्गितं करोति। दृसनिजनि मूलसूत्रं पश्यामश्चेत् तर्हि तत्र सूत्रं वर्तते दृसनिजनिचरिचटि चटिभ्यो ञुण्, पुनः वदामि, दृसनिजनिचरिचटिभ्यो ञुण्। अत्र इदानीं प्रत्ययः परिवर्तितः, ञुण् इति वर्तते। तत्र व्याख्याता कथयति, प्रथमपदस्य विग्रहं, पञ्चम्यन्तं पदं यत् प्रथमं पदं वर्तते तस्य विग्रहं ज्ञापयति। दृविदारणे षणुदाने जनजनने चरगतौ चटभेदने येषां द्वन्द्वात् पञ्चमी भवति, पञ्चम्याः बहुवचनं भवति। सम्यक्। तर्हि एतेभ्यः कः प्रत्ययः? ञुण् इति प्रत्ययः भवति। सम्यक्। अत्र क्वचित् चटि इत्यस्य स्थाने चटि एतदनन्तरं रः धातुः अपि दृश्यते क्वचित् पाठे। अस्तु, अस्माकं पुरतः यः पाठः अस्ति वयं तमेव स्वीकृत्य गच्छामः। ञुण् प्रत्ययः कर्तृर्थे भवति। आद्यः शब्दः तत्र दीर्यते दारु, दारु इति उदाहृतः वर्तते। सम्यक्। व्याख्याता कथयति दार् इति नाम दृ ञुण्, ञुण् ञिदपि वर्तते णिदपि वर्तते। ञित्करणं तु अस्य तदेव स्वरविशेषप्रयोजनार्थं। व्याख्याता कथयति काष्ठं दार्विन्धनं त्वेदः, नाम काष्ठस्य पर्यायशब्दाः अत्र अमरकोशे ये उक्ताः वर्तन्ते ते अत्र पठिताः इत्यमरः इत्यपि कथयति। अग्रे च अचोण्यणिति वृद्धिः। सम्यक्। ततः द्वितीयः धातुः सूत्रे वर्तते सनि, अर्थात् षणुदाने। तर्हि तस्य सः शोपदेशः धात्वादेशः सः सन् अपि च ञुण्, ञुणः उ अवशिष्यते। अत्रापि उपधः वृद्धिः। सान् उ सानु, मूले उक्तवान् खलु, स्नुः प्रस्थः सानुरस्त्रियां। कथयति अस्मिन् अर्थे कोशं प्रमाणयति, स्नुः प्रस्थः सानुरस्त्रियाम्, एवं खलु। तत्र प्रस्थार्थे अयं शब्दः प्रयुज्यते। प्रस्थः इति तत्र परिमापकपात्रविशेषार्थे अपि प्रयुज्यते शब्दः। अतः तस्मिन् अर्थे अयं सानुशब्दः भवति इति उच्यमानं वर्तते। अपि च अन्येपि शिखरं, शृङ्गं, शैलशिला इत्यादयः अपि अर्थाः सानुशब्दस्य दृश्यन्ते। सम्यक्। अग्रे धातुः वर्तते जनि, जनजनने इति कथयति खलु। तर्हि कथयति जनधातोर् ञुणिरूपमाः जानु, जानु जानुनी नाम नपुंसकलिङ्गमस्ति इति तत्र ध्वनयितुं। व्याख्याता कथयति अत उपधायाः इत्यनेन उपधः वृद्धिः इति भावः। तत्तु गत उदाहरणे अपि आसीत्। सम्यक्। कथयति ननु यदुक्तम् अत उपधायाः वृद्धौ जानु इति रूपम् इति तदसङ्गतं, कुतः असङ्गतं? जनिवध्योश्च इत्यनेन अनयोः उपधायाः वृद्धिः न स्यात्। पूर्वं सूत्रं पठितमस्ति अस्माभिः इदानीम् अष्टाध्यायीसूत्रं। न स्यात् चिणि ङिणिति कृति च इत्यर्थकेन वृद्धिनिषेधः इत्याशङ्क्याः अनुबन्धद्वयसामर्थ्यादिति। कथयति इह जनिवध्योश्च इति न निषेधः अनुबन्धद्वयसामर्थ्यात्, एवं खलु। कथयति एकेनैव अनुबन्धेन अन्यत्र वृद्धौ अत्र निषेधे च सिद्धे द्वयनुबन्धकरणम् अत्रापि वृद्धिर्भवितव्या
वस्तुतः अत्रापि वृद्धिः भाव्या इति वक्तव्यम्। सम्यक्। यतः भूधातोः तव्यत् प्रत्ययः कर्तृर्थे न भवति, कर्मार्थे न भवति, भावे एव भवति। यतः भूधातुः अकर्मकः अथवा अन्तर्भावितृण्यर्थो वा अत्र ग्राह्यः, वृद्धिर्भवितव्या इत्यादिषु। अस्तु, नाम कविप्रयोगस्य विषये अत्र उच्यमानमस्ति। पादटिप्पणीकारेणापि अयं विचारः उपस्थापितः वर्तते। अस्तु, वृद्धिर्भवितव्या इति ज्ञापनार्थमिति बोध्यं। सम्यक्। तदेव उक्तम्, अनुबन्धद्वयसामर्थ्यात् प्रवृत्तिजनिबद्धोश्चेति न प्रवर्तते इति भावः। अतः जानु, जानुनि, जानूनि इत्यादीनि रूपाणि सिद्ध्यन्ति। सम्यक्। अग्रिमः धातुः दृश्यते मूले, चर धातुः, नाम सूत्रे चर गत्यर्थकः अयं धातुः भवति। तत्र कथयति, चरधातोः ञुणि उपधावृद्धौ चारु इति रूपं नपुंसकलिङ्गोऽयं। चारु, रम्यं। सम्यक्। अग्रे धातुः वर्तते तत्र चाटु, चट इति धातुः पठितः खलु, भेदनार्थकः। तस्मात् ञुणि उपधावृद्धौ चाटु प्रियं वाक्यम् इत्युक्तं मूले। सम्यक्। व्याख्याता वदति, ननु उपधावृद्धेर्नित्यत्वात् चाटु इत्येव भाव्यं, न तु च्यटु इति। प्रयुञ्जते तु कवयः कथमिति आशङ्कायामाह। नाम कवयः तु प्रयोगं कुर्वन्ति, कथयति मृगैवादित्वात् कुप्रत्यये चटु इत्यपि। सम्यक्। तत्र अस्मिन् एव पादे, नाम प्रथमेव पादे वयं तत्र अग्रे गत्वा सूत्रं पठिष्यामः। मृगैवादयश्च एते कुप्रत्ययान्ताः निपात्यन्ते इति अग्रे पठिष्यते इदं सूत्रं। सम्यक्। अतः किं कथयति, मृगैवादित्वात् कुप्रत्यये चटु इत्यपि। सम्यक्। अतः चटु इत्यस्य प्रयोगस्यापि एवं प्रकारान्तरेण सिद्धिः कर्तुं शक्यते, यः च अयं प्रयोगः कविभिः व्यवह्रियमाणः दृश्यते। चाटु इति तु भवत्येव, चाटु प्रियं वाक्यम्। अस्तु, ततः अस्मिन् सूत्रे तावानेव विशेषः। अग्रिमं सूत्रमधुना पठामः, चतुर्थं सूत्रं प्रथमपादस्य अथवा उणादिप्रकरणस्य अस्य। किञ्जरयोः श्रिणः इति। तत्र किञ्जरयोः इति सप्तमीविभक्तेः द्विवचनं भवति। किञ्च जरा च, किञ्जरेतयोः, किञ्जरयोः श्रिणः। तत्र श्रुश्च, श्रु च इण च, तयोः समाहारः शृण् यण् भवति। तस्मात् शृणः। तत्र गतसूत्रं यत् पठितं, दृसनिजनिचरिचटिभ्यो ञुण्, ततः ञुण् इति अनुवर्तते। व्याख्याता कथयति, सूत्रार्थं पश्यन्तु, किञ्जर एतयोः श्रु इण आभ्यां ञुण् स्यात्। किम् इति उपपदे सति श्रुधातोः ञुण्, जर इति उपपदे सति इणधातोः युण् इति प्रत्ययः भवति इति सूत्रस्य अर्थः भवति। यथा सङ्ख्यमन्वयः जर इत्येव दृश्यते व्याख्यायां तु, जरा इति तु द्रष्टव्यम्। अस्तु, किमि नाम किमि उपपदे श्रुधातोः ञुणि उदाहरति। किंशारुरिति मूले अस्ति खलु। किं शृणाति इति किंशारु। सम्यक्। तत्र धान्यविशेषः
अपि किंशारु इति शब्देन उच्यते। विशिष्टः अर्थः यदि स्यात् तर्हि तत्तु अग्रे उच्येत कदाचित्, अथवा किमपि नाशयति तत् किंशारु इति स्यात्। तत्र नाम श्रुहिंसायाम् इति धातुः स्वीकृतः खलु। सम्यक् इति तत्र मूले उक्तं शृणाति इति किंशारु सस्यशूकं वाणश्च। सम्यक् तत्र मेदिनीकोशस्य उदाहरणं नाम अयम् अर्थः उच्यमानः अस्ति किं सस्यशूकं वाणश्च। मेदिनीकोशस्य उदाहरणमपि कथयन् किंशारुर्न पुल्लिङ्गे भवति शब्दः, सस्यशूके विशिखे कङ्कपक्षिणी नाम सस्यशूकार्थे विशिकार्थे कङ्कपक्षिण्यर्थे पक्ष्यर्थे च अयं शब्दः भवति। अयं शब्दः किंशारु इति शब्दः प्रयुज्यते इति भावः। इति इदं जर उपपदे इणधातोः ञुण् अपि च किंशारु इत्यत्र अवगतं खलु, नाम श्रु इत्यत्र ऋवर्णस्य वृद्धिः भवति आर् इति, ततः किंशारु इति सिद्ध्यति। ञुणः तु उ इत्येव अवशिष्यते। जराम् एति जरायुः गर्भाशयः इति कथयति। तर्हि जराम् इत्येव, तर्हि व्याख्यायामपि तत्र जरा इति वक्तव्यं, किं जरा इति। सम्यक् ततः क्षन्तव्य किञ्जर इति न, नाम सूत्रे किञ्जरा जरा वर्तते आकारान्त इति अवगन्तव्यं। जराम् एति जरा, जरा इति उपपदे सति ञुणि तत्र प्रकृते किंशारुः इत्यत्र वृत्तिः कृता, रूपं योजितं तावदेव। अत्र तु जरा इ ञुण् इति अस्ति। इ इति नाम धातोः इ इति यः अवशिष्टः तस्य स्थाने ऐ इति आदेशः। जरा ऐ उ आय आदेशः, जरा आय उ। सम्यक् ततः सवर्णदीर्घः जरायु। सम्यक् इति रूपं सिद्धं भवति। सस्य ऋत्विसर्गे सति जरायुः कः गर्भाशय इत्यर्थः। गर्भाशयो जरायुः स्यात् इति मूले वचनमपि उक्तं, कोशवचनम् अस्ति वा इति द्रष्टव्यम्। अयम् एतावान् विशेषः अस्मिन् सूत्रे भवति। इदानीं वयम् अग्रिमं सूत्रं पठामः। मूले व्याख्यायाञ्च सूत्रं दृश्यते अग्रिमं पञ्चमं त्रोरश्चलः इति। तरन्ति अनेन वर्णाः इति तालु। आदौ सूत्रस्य अर्थः द्रष्टव्यः। व्याख्याता कथयति त्रः रः इति छेदः। सम्यक् त्रः इति तृ इत्येतस्य पञ्चम्यन्तं भवति, रः इति षष्ठ्यन्तं, च इति तु अव्ययपदं भवति, लः इति प्रथमान्तं भवति। व्याख्याता कथयति त्रः रः इति छेदः तृप्लवनसन्तरणयोः इत्यस्मात् ञुण् स्यात्। सम्यक् रेफस्य च लकारः भवति, तत्र धातोः वृद्धिं विधाय तरन्ति अनेन तालुः। सम्यक् तर्हि गतसूत्र नाम तदेव दृसनिजनिचरिचटिभ्यो ञुण् इत्यतः ञुण् इति स्वीक्रियते। तृ ञुण् तृ उ वृद्धिः, ऋ इत्यस्य स्थाने आर्, तार् उ रपरसति वृद्धिः एवं खलु, तार् उ तारु। अपि च एतेनैव सूत्रेण त्रोरोश्च रेफस्य लत्वं, तदेव व्याख्यातृ उक्तं रेफस्य च लकारो भवति इत्यर्थः। तरन्त्यनेन तालु मूले उक्तं खलु तरन्त्यनेन वर्णाः इति तालु। सम्यक् वृद्धौ रेफस्य लकारः इत्यर्थः। अस्तु, तत्सर्वम् अस्माभिः उक्तमेव इति एतावानेव विशेषः अस्मिन् सूत्रे भवति।
अग्रे तत्र सूत्रमग्रिमं पठ्यते मूले व्याख्यायां च कृके वचः कश्च इति। कृके वकः वचः कश्च, कृके इति सप्तम्यन्तं भवति, वचः इति पञ्चम्यन्तं भवति, कः इति विधिमानं प्रथमान्तं भवति, च इति अव्ययपदं भवति। दृसनिजनिचरिचटिभ्यो ञुण् इत्यतः ञुण् इत्यनुवर्तते, अतः सूत्रार्थः व्याख्यात्र उच्यमानः वर्तते। कृके उपपदे वचधातोः ञुण् स्यात्, चकारस्य च ककारः इत्यर्थः। एवं खलु कथयति चजोः कुघिण्यतोः इत्यनेन अप्राप्तौ कविधिरयम्। सम्यक्। तत्र उदाह्रियते कृकवाकुरिति। तत्र आम् मूले उक्तं खलु कृकेन गलेन, गलभागेन कण्ठभागेन वक्ति इति कृकवाकुः। कथयति वचधातोर्ञुणि नाम कृक उपपदे सति, कृकः नाम कण्ठः अथवा गलम् इति उक्तं खलु मूले। वचधातोः ञुणि तर्हि वृक वच् उ उपधः वृद्धौ कृक वाच् उ कृकवाचु इति जातं खलु। तद् व्याख्याता कथयति उपधः वृद्धौ चस्य कत्वे रूपं कृकवाकु। अग्रे कथयति कृकवाकु शब्दार्थं विवृणन् कोशमाह कृकवाकुर्मयूरे चेत्यादिना मूले पश्यन्तु। कृकवाकुर्मयूरे च सरटे चरणायुधे च, सरटे च एतदनन्तरं प्रायः चरणायुधे इति स्यात् वा चरणायुधे इति स्यात् वा, प्रायः चरणायुधे इत्येव स्यात्। सम्यक्। नाम मयूरः, सरटः, चरणायुधः, एतेषु अर्थेषु अयं कृकवाकुशब्दः प्रयुज्यते। अन्यत्तु सर्वं स्पष्टं, परन्तु को नाम सरटः इति द्रष्टव्यं। तत्र कृकलासः इति कथयति। कृकलासः इत्यमरः, आमामां, तत्र एकः जीवविशेषः, सः यत्र उपविशति तत्रत्यं वर्णमेव गृह्णाति, सोऽपि कृकवाकुः इति भवति इति भावः। मयूरार्थे अपि प्रयुज्यते, चरणायुधविशेषार्थे अपि प्रयुज्यते इति विश्वः मूले उक्तवान् खलु। नाम विश्वकोशे इत्थम् उक्तं वर्तते इति भावः। सम्यक्। इति एतत् सूत्रगतः विशेषः। इदानीम् अग्रिमं सूत्रं वयं पठामः। व्याख्याता इङ्गितं करोति भ्रूमृषीतृ, सूत्रं मूले पठामः। चरित सरित निधनिमि मस्जिभ्य उः, पुनः पठ्यते। भ्रूमृषीतृचरित सरित निधनिमि मस्जिभ्य उः। पश्यामः कथमस्य विग्रहः वर्तते। प्रथमः नाम अत्र पञ्चम्यन्तं यत् पदं वर्तते तत्र केषां धातूनां समाहारः अस्ति। सूत्रे मूले प्रथमतया भृ इति दृश्यते खलु, भ्रियभरणे इति धातुः अस्ति, व्याख्याता कथयति। तथा मृ इति दृश्यते खलु, मृङ् प्राणत्यागे इति धातुः अस्ति। तथा शी इति दृश्यते खलु, शीङ् स्वप्ने इति धातुः अस्ति। तथा तृ इति दृश्यते, तृ प्लवनसन्तरणयोः। ततः चरि इति दृश्यते, तत्र इकानिर्देशः कृतः वर्तते, चरगतौ। ततः त्सर इति दृश्यते, त्सर छद्मगतौ। ततः तनि इति दृश्यते। एवं खलु, सरि इति इकानिर्देशः अस्ति, तनु इत्येतस्यापि सूत्रे इकानिर्देशः वर्तते, तनु विस्तारे इति व्याख्याता कथयति। ततः धनि इकानिर्देशः अस्ति सूत्रे, तत्र धातुः धनधान्ये। ततः मि इति दृश्यते, डुमियप्रक्षेपणे इति धातुः अस्ति। ततः
मस्जि इति दृश्यते। डुमस्जो शुद्धौ, टुमस्जो शुद्धौ, सम्यक्। येषां द्वन्द्वात् पञ्चमी, सम्यक्। अपि च द्वितीयं पदं वर्तते उः, कथयति एभ्यः उः प्रत्ययः स्यात् इति अत्र उक्तम्। कथयति उणि कृते उविधानं वृद्धिभावार्थं, नाम उण एव कर्तुं शक्यते स्म खलु इति चेत् तथापि न कृतं। किमर्थं? यतः णकारः अनुबन्धः अत्र नापेक्षितः, अतः उण न विहितः इति भावः। समीचीनं। कर्तृर्थे एव सर्वत्र प्रत्ययः, अयमपि कर्तृर्थे एव इति भावः। ततः कथयति, उदाहरणविषये चर्चां करोति। भृञधातो रुप्रत्यये उदाहरति भरुरिति मूले। भरति बिभर्ति गणद्वयस्थः धातुः चेत्, बहुवादिकश्चेत् भरति, बिभर्ति चेत् जुहोत्यादिकः। भरति बिभर्ति, तत्र भृ उ खलु। भृञधातु एकः बहुवादिकः, अपरः जुहोति, सत्यं, मया सम्यगेव उक्तम्। अस्तु, तर्हि भृ उ धातोः गुणः केन? सार्वधातुक आर्धधातुकयोः, अतः भरु। भर् उ, भरु विभक्तिकार्ये कृते भरुः इति अर्थः भवति। स्वामी हरश्च, व्याख्याता कथयति स्वामी हरश्च, मूले उक्तं खलु, कथयति भरुः स्वर्णे हरे पुंसि। स्वामी इति अर्थः तु नोक्तः, स्वर्ण इत्यस्य को अर्थः? पुंसि इति कोशादिति भावः। अस्तु, अग्रिमः धातुकः अस्ति शीङ् स्वप्ने इति खलु धातुः, सूत्रे अग्रिमः। तत्र कथयति शयुरिति। ततः मृधातोः विषये कथयन् अस्ति। न मृधातुः विषये व्याख्यात्रा न उक्तं। वस्तुतः सूत्रे तु अग्रिमः धातुकः मृधातुः अस्ति, तस्य मूले स्पष्टता अस्ति, अतः व्याख्यात्रा न उक्तं। मूले पश्यन्तु, म्रियन्ते अस्मिन् भूतानि, मरुर्निर्जलदेशः। मृधातोः उप्रत्यये गुणे च सति मरुः इति, तत्र भूतानि न तिष्ठन्ति, गच्छन्ति चेत् मरणमेव इति भावः। तर्हि अत्र एवं रीत्या अर्थः ग्राह्यः। तर्हि अधिकरणे उप्रत्ययः भवति अत्र, अत एव म्रियन्ते अस्मिन् भूतानि। तर्हि बहुलग्रहणसामर्थ्यादेव तादृशी व्युत्पत्तिः अत्र अवगन्तव्या। शयुः, शेते शयुः अजगरः एवं खलु कथयति। तर्हि शी धातुः अस्ति, ततः उप्रत्ययः धातोः गुणः अयादेशः शे उ शय उ शयु, ततः विभक्तिकार्ये कृते शयुः इति सिद्ध्यति। अजगरे शयुरिति अमरादाः शयुरजगर इति मूले उक्तं खलु, शयुः अजगरः, सम्यक् इति अस्ति। अग्रे धातुः तृ इति भवति खलु, तत्र कथयति। अन्यानि उदाहरणानि स्पष्टानि एव इति कृत्वा व्याख्यात्राणोक्तानि, परन्तु मूले तु तत्र यानि उक्तानि सन्ति अस्माभिः च साधनीयानि सन्ति। तरुर्वृक्षः, तृप्लवनसन्तरणयोः इत्युक्तं खलु। अतः तृधातोः उप्रत्ययः, धातोः गुणः सार्वधातुक आर्धधातुकयोः इत्यनेन तर् उ, तरु विभक्तिकार्ये कृते तरुः इति प्रयोगः सिद्धः भवति। अग्रे सूत्रे अस्ति चर् इति धातुः। ततः आरभ्य वयम् अग्रिमे पाठे पठिष्यामः चरन्ति भक्ष्यन्ति देवा इत्यादिकम्। अद्यतनपाठः तावत् अत्रैव उपसंह्रियते। मङ्गलं कुर्मः। श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिरहर्दिवं तोष्टुयमानोऽप्यगुणो विभुर्विजयतेतरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अधकथ्यन्ते तृतीयाध्यायगोचराः। एवञ्च
उणादिप्रकरणस्य प्रथमपादस्य प्रथमः पाठः अस्माकं क्रमे सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः भवद्भ्यः।